सप्तश्लोकी दुर्गा शिवोवाच देवी त्वं भक्तसुलभै सर्वकार्यविधायिनी कलौ हि कार्यसिद्ध्यर्थमुपायं ब्रूहि यत्नतः। देव्युवाच शृणु देव प्रवक्ष्यामि कलौ सर्वेष्टसाधनं मया तवैव स्नेनाप्यं वा स्तुति प्रकाश्यते। ओम श्री दुर्गा सप्तश्लोकी स्तोत्र मंत्र नारायण ऋषि अनुष्टुप छंद श्री महाकाली महालक्ष्मी महासरस्वत्यो देवता श्री दुर्गा प्रीत्यर्थम सप्तश्लोकी दुर्गा पाठे विनियोग। ओम ज्ञानावचेतांसी देवी भगवती सा बलादाकृष्य मोहाय महामाया प्रयच्छति दुर्गे स्मृता रसभीतिमशेष जन्तो स्वस्थै स्मृता मतमती विश्वां ददासि। दारिद्र्य दुःखवारणिका त्वदन्य सर्वोपकार करणाय सदा दृष्टा सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोऽस्तुते। शरणागत परित्राण परायणे सर्वस्यार्थ हरे देवी नारायणी नमोऽस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयवस्त्राय नो देवी दुर्गे देवी नमोऽस्तुते। रोगान् शेषान् पहंसि दुष्टा रुष्टा तु कामान् सकलान् भीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता हि आश्रयतां प्रयान्ति। सर्वबाधा प्रशमनं त्रैलोक्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैर्विनाशनं। श्रीदुर्गाष्टोत्तरशतनाम स्तोत्रम्। ईश्वर उवाच शतनाम प्रवक्ष्यामि शृणुष्व कमलानने यस्य प्रसादमात्रेण दुर्गा प्रीता भविष्यति। ओम सती साध्वी बहुप्रीता भवानी भवमोचनी आर्या दुर्गा जया चाध्या त्रिनेत्रा शूलधारिणी पिनाकधारिणी चित्रा चंडघंटा महातपा मनोबुद्धिरहंकारा चित्तरूपा चिताचिति सर्वमंत्रमयी सत्ता सत्यानंद स्वरूपिणी अनंता भावनी भाव्या भव्या भव्या सदागति। सांभवी देव माता च चिंता रत्न प्रिया सदा सर्वविद्या दक्षि कन्या दक्षि यज्ञ विनाशनी पर्णा अनेक वर्णा च पाटला पाटलावती पट्टांबर परिधाना कमल मंजीर रंजनी अमेय विक्रमा क्रूरा सुंदरी सुरसुंदरी वनदुर्गा च मातंगी मतंग मुनि पूजिता ब्राह्मी माहेश्वरी चैन्द्री कौमारी वैष्णवी तथा चामुंडा शैववाराही लक्ष्मीश्च पुरुषाकृति विमलोत्कर्षणी ज्ञाना क्रिया नित्या च बुद्धिदा बहुला बहुल प्रेमा सर्ववाहन वाहना निशुंभ शुंभननी महिषासुरमर्दिनी मधुकेटवहन्त्री च चंडमुंड विनाशिनी सर्वासुर विनाशा च सर्वदानवघातिनी सर्वशास्त्रमयी सत्या सर्वास्त्रधारिणी तथा अनेक शस्त्रहस्ता च अनेकास्त्रस्य धारिणी कुमारी चैक कन्या चै कैशोरी युवती यति अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा महोदरी मुक्तकेशी घोररूपा महाबला अग्निज्वाला रौद्रमुखी कालरात्रिस्तपस्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी शिवदूती कराली च अनंता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी। यदं प्रपठिन्नित्यं दुर्गा नाम शताष्टकं नासाध्यं विद्यते देवी त्रिषु पार्वती। धनं धान्यं सुतं जायां हयं हस्तिनमेव च चतुर्वर्गं तथा चान्ते लभेन मुक्तिं च शाश्वतीं। कुमारीं पूजयित्वा तु ध्यायत्वा देवीं सुरेश्वरीं पूजयेत् परया भक्त्या पठेन्नाम शताष्टकम् तस्य सिद्धिर्भवेद् देवी सर्वैः सुरवरैरपि राजानो दासतां यान्ति राज्यश्रियं वाप्नुयात्। गौरोचनलाक्तकुङ्कुमेन सिन्दूरकर्पूरमधुत्रयेण विलिख्य यन्त्रं विद्राविदिज्ञो भवेत् सदा धारयति पुरारी। भौमावास्यानिशामग्रे चन्द्रै शतविशामगति विलिख्य प्रपठेत स्तोत्रं स भवेत् सम्पदां पदम्।